नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म अद्य वयं शिशुपालवध महाकाव्यस्य प्रश्नोत्तरस्य एकादश भागस्य विषये आलोचनां करिष्यामः। अतः अयान्तु विषयारम्भं करिष्यामः। भुवनत्रयं किं स्वर्ग मर्त्य पातालम् इति कति भुवनानि सन्ति? चतुर्दश भुवनानि सन्ति। अतिरागात् इत्यस्यार्थः कः? प्रेमाधिक्यात् दशमशिरः कः? रावणः। दशाननः कः? रावणः। चिकतिषुः कीदृशोऽयं प्रयोगः? कर्तुम् इच्छुः सनन्त प्रयोगः। इष्टसाहसः अत्र इष्टशब्दस्यार्थः कः? प्रियः। प्रसादः कः? वरः। आनन्द प्रसन्नता। पिनाकधनुः कस्य भवति? शिवस्य। शिवस्य धनुषः नाम किं? पिनाकः। पिनाकी कः? शिवः। कः शिवं संतोषाय स्वशिरः कर्तयित्वा शिवाय समर्पयत्? रावणः। नवशिरांसि कः कर्तयत्? रावणः। नवशिरांसि कर्तयित्वा अग्नौ कः हवनम् अकरोत्? रावणः। रावणस्य नवशिर कर्तन विषयः कस्मिन् पुराणे आलोचिताः अस्ति? शिवपुराणे। समुत्क्षिपन् इत्यस्यार्थः कः? प्रक्षिपन्। पृथिवीभृताः के पर्वताः अन्यपक्षे राजानः? रावणाय वरं कः अददात्? शिवः। शूलः कस्य आयुधः भवति? शिवस्य। शूली कः? शिवः। रावणः कं पर्वतं प्रक्षिपत्? कैलासपर्वतं। रावणः कं पर्वतं स्वहस्तेन उत्तोलयत्? कैलासपर्वतं। त्रासः शब्दस्यार्थः कः? सम्भ्रमः। तुषाराद्रिः कः? कैलासपर्वतः शिवार्थे भवति। शिवस्य पत्नी का? पार्वती। पार्वती कस्मात् भयं प्राप्नोत्? रावणः यदा कैलासपर्वतम् उत्तोलनम् अकरोत् तदा कंपनम् अभूत्। तत्क्षणे पार्वती पर्वतकंपन कारणात् भयम् आप्नोत्। शिवस्य कंठाश्लेषं का अकारयत्? पार्वती। आश्लेष शब्दस्यार्थः कः? आलिंगनम्। पार्वत्याः आश्लेष सुखं कः अन्वभूत्? शिवः। निष्क्रयम् इत्युक्ते किं? निष्कृतिः। कैलासपर्वतं कः वामचरणाङ्गुल्या प्रक्षेपयत्? शिवः। कैलासपर्वतम् अधः कस्य हस्तौ अतिष्ठताम्? रावणस्य। शिवताण्डवस्तोत्रम् विरचय्य शिवं कः सन्तोषयत्? रावणः। पुरी का नगरी? अवस्कन्धः इत्यस्यार्थः कः? अवरोधः। नन्दनं कस्य वनं भवति? इंद्रस्य। इंद्रोद्यानस्य अथवा वनस्य नाम किं? नन्दनम्। अमराः के भवन्ति? देवाः। अमराङ्गनाः काः? स्वर्गाङ्गनाः। अप्सरसाः इति। अमराङ्गनानाम् अपहरणं कः अकरोत्? रावणः। नमूचिः कः? इंद्राः तथा मधुसूदनाः। नमूचिद्विष कः?
राक्षस रावणाः तथा इंद्रस्य नगरीयाः नाम किम् अमरावती अमरावती कस्य नगरस्य नाम भवति इंद्रस्य दिवाः के स्वर्गाः दिवारात्रं कः स्वर्गम् आक्रमत् रावणः बलिः कः रावणः नंदनवनं कः अलूलत् रावणः सलीलम् इत्युक्ते किम् जलम् अभ्रमाः के दिक्करिण्याः अथवा दिक्पालाः अद्य एतावत्पर्यन्तम् एकादश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः द्वादश भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।